हरिः ॐ। अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः, गायत्री छन्दः, आदित्यो देवता, हंससोऽहमग्निनारायणयुक्तं बीजं, हृल्लेखा शक्तिः, वेदादिसर्गसंयुक्तं कीलकं, चतुर्विधपुरुषार्थसिद्ध्यर्थे विनियोगः। ॐ षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः। सूर्य आत्मा जगतस्तस्थुखश्च सूर्याद् वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्यो अन्नम् आत्मा। नमस्त आदित्य त्वमेव केवलं कर्म कर्तासि। त्वमेव प्रत्यक्षं ब्रह्मासि। त्वमेव प्रत्यक्षं विष्णुरसि। त्वमेव प्रत्यक्षं रुद्रोऽसि। त्वमेव प्रत्यक्षं मृगसि। त्वमेव प्रत्यक्षं यजुरसि। त्वमेव प्रत्यक्षं सामासि। त्वमेव प्रत्यक्षम् अथर्वासि। त्वमेव सर्वं छन्दोसि। आदित्याद् वायुर्जायते। आदित्याद् भूमिर्जायते। आदित्यादापो जायन्ते। आदित्याद् ज्योतिर्जायते। आदित्याद् व्योमदिशो जायन्ते। आदित्याद् देवा जायन्ते। आदित्याद् वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति। असावादित्यो ब्रह्म। आदित्योऽन्तःकरणमनो बुद्धिचित्ताहङ्काराः। आदित्यो वै व्यानः समानो दानो प्राणः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः। आदित्यो वै वाक्पाणिपादपायुपस्थाः। आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमनविसर्गानन्दाः। आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः। नमो मित्राय भानवे मृत्योर्मां पाहि भ्राजिष्णवे हेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु। सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः। चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविताधरात्तात् सविता नः सुवतु सर्वतातिं सविता नो रासतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म घृणिरिति द्वे अक्षरे। सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि। एतस्यैव सूर्याष्टाक्षरो मनुः। यः सदा हर हर जपति स वै ब्राह्मणो भवति। स वै ब्राह्मणो भवति। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवाग्मुसस्तनूभिर्व्यशे महि देवहितं जदायुः। ॐ शान्ति शान्ति शान्तिः।